दुर्गाधीशो धृतिज्ञो धृतिनुति विषयो दूरदृष्टिर्दुरीशो दिव्यादिव्यैकराज्यो धृतिचर विषयो दूरवीक्षो दरिद्रः देवैः संकीर्तनीयो दलितदलदयादानदीक्षैकनिष्ठो दानी दीनातिहारी भवदवदहनो दीयतां दृष्टिवृष्टिः क्षेत्रज्ञः क्षेत्रनिष्ठः क्षयकलितकलः क्षात्रवर्गैकसेव्यः क्षेत्राधीशोऽक्षरात्मा क्षितिप्रधिकरणः क्षालितः क्षेत्रदृश्यः क्षोण्याक्षीणोऽक्षरज्ञो क्षरप्रधुकलितः क्षीणवीणैकगेयः क्षौरः क्षोणीद्रवर्ण्यः क्षयतु मम बलक्षीणतां सक्षणं सः पुरः क्रूरैककर्मा कलितकलकलैः कीर्तनीयः कृतिज्ञः कालः कालैककालो विकलितकर्णः कारणाक्रान्तकीर्तिः कोपः कोपैपकुप्यन् कुपितकरकराघातकीलः कृतान्तः कालव्यालालिमालः कलयतु कुशलं वः करालः कृपालुः गौरीस्नेहित्युमोदितां गणपतिः सुण्डामृतं वर्षताद् नन्दीशः शुभवृष्टिमावितनुतां श्रीमान् गणाधीश्वरः वायुः सान्द्रसुखावः प्रवहतां देवाः समृद्धादयाः सम्पूर्तिदधतां सुखस्य नितरां विश्वेश्वरः प्रीयताम् श्रीविश्वेश्वरमन्दिरं प्रविलसेत् सम्पूर्णसिद्धं शुभं पुष्टं तुष्टसुखाकरं प्रभावतं सम्मोदमोदवहम् एतद्दर्शनकामना जगति सञ्जायेत सन्निन्दतः सर्वेषां भगवान् महेश्वर कृपापूर्णो निरीक्षेतनः दुर्गाधीशो धृतिज्ञो धृतिनुति विषयो दूरदृष्टिर्दुरीशो दिव्यादिव्यैकराज्यो धृतिचर विषयो दूरवीक्षो दरिद्रः देवैः संकीर्तनीयो दलितदलदयादानदीक्षैकनिष्ठो दानी दीनातिहारी भवदवदहनो दीयतां दृष्टिवृष्टिः क्षेत्रज्ञः क्षेत्रनिष्ठः क्षयकलितकलः क्षात्रवर्गैकसेव्यः क्षेत्राधीशोऽक्षरात्मा क्षितिप्रधिकरणः क्षालितः क्षेत्रदृश्यः क्षोण्याक्षीणोऽक्षरज्ञो क्षरप्रधुकलितः क्षीणवीणैकगेयः क्षौरः क्षोणीद्रवर्ण्यः क्षयतु मम बलक्षीणतां सक्षणं सः पुरः क्रूरैककर्मा कलितकलकलैः कीर्तनीयः कृतिज्ञः कालः कालैककालो विकलितकर्णः कारणाक्रान्तकीर्तिः कोपः कोपैपकुप्यन् कुपितकरकराघातकीलः कृतान्तः कालव्यालालिमालः कलयतु कुशलं वः करालः कृपालुः गौरीस्नेहित्युमोदितां गणपतिः
सुण्डामृतं वर्षताद् नन्दीशः शुभवृष्टिमावितनुतां श्रीमान् गणाधीश्वरः वायुः सान्द्रसुखावः प्रवहतां देवाः समृद्धादयाः सम्पूर्तिदधतां सुखस्य नितरां विश्वेश्वरः प्रीयताम् श्रीविश्वेश्वरमन्दिरं प्रविलसेत् सम्पूर्णसिद्धं शुभं पुष्टं तुष्टसुखाकरं प्रभावतं सम्मोदमोदवहम् ये तद्दर्शनकामना जगति सञ्जायेत सन्निन्दतः सर्वेषां भगवान् महेश्वर कृपापूर्णो निरीक्षेतनः दुर्गाधीशो धृतिज्ञो धृतिनुतिविषयो दूरदृष्टिर्दुरीशो दिव्यादिव्यैकराज्यो धृतिचरविषयो दूरवीक्षो दरिद्रः देवैः संकीर्तनीयो दलितदलदयादानदीक्षैकनिष्ठो दानी दीनातिहारी भवदवदहनो दीयतां दृष्टिवृष्टिः क्षेत्रज्ञः क्षेत्रनिष्ठः क्षयकलितकलः क्षात्रवर्गैकसेव्यः क्षेत्राधीशोऽक्षरात्मा क्षितिप्रधिकरणः क्षालितः क्षेत्रदृश्यः क्षोण्याक्षीणोऽक्षरज्ञो क्षरप्रधुकलितः क्षीणवीणैकगेयः क्षौरः क्षोणीद्रवर्ण्यः क्षयतु मम बलक्षीणतां सक्षणं सः पुरः क्रूरैककर्मा कलितकलकलैः कीर्तनीयः कृतिज्ञः कालः कालैककालो विकलितकर्णः कारणाक्रान्तकीर्तिः कोपः कोपैपकुप्यन् कुपितकरकराघातकीलः कृतान्तः कालव्यालालिमालः कलयतु कुशलं वः करालः कृपालुः गौरीस्नेहित्युमोदितां गणपतिः सुण्डामृतं वर्षताद् नन्दीशः शुभवृष्टिमावितनुतां श्रीमान् गणाधीश्वरः वायुः सान्द्रसुखावः प्रवहतां देवाः समृद्धादयाः सम्पूर्तिदधतां सुखस्य नितरां विश्वेश्वरः प्रीयताम् श्रीविश्वेश्वरमन्दिरं प्रविलसेत् सम्पूर्णसिद्धं शुभं पुष्टं तुष्टसुखाकरं प्रभावतं सम्मोदमोदवहम् ये तद्दर्शनकामना जगति सञ्जायेत सन्निन्दतः सर्वेषां भगवान् महेश्वर कृपापूर्णो निरीक्षेतनः दुर्गाधीशो धृतिज्ञो धृतिनुतिविषयो दूरदृष्टिर्दुरीशो दिव्यादिव्यैकराज्यो धृतिचरविषयो दूरवीक्षो दरिद्रः देवैः संकीर्तनीयो दलितदलदयादानदीक्षैकनिष्ठो दानी दीनातिहारी भवदवदहनो दीयतां दृष्टिवृष्टिः क्षेत्रज्ञः क्षेत्रनिष्ठः क्षयकलितकलः क्षात्रवर्गैकसेव्यः क्षेत्राधीशोऽक्षरात्मा क्षितिप्रधिकरणः क्षालितः क्षेत्रदृश्यः क्षोण्याक्षीणोऽक्षरज्ञो
क्षरप्रधुकलितः क्षीणवीणैकगेयः क्षौरः क्षोणीद्रवर्ण्यः क्षयतु मम बलक्षीणतां सक्षणं सः पुरः क्रूरैककर्मा कलितकलकलैः कीर्तनीयः कृतिज्ञः कालः कालैककालो विकलितकर्णः कारणाक्रान्तकीर्तिः कोपः कोपैपकुप्यन् कुपितकरकराघातकीलः कृतान्तः कालव्यालालिमालः कलयतु कुशलं वः करालः कृपालुः गौरीस्नेहित्युमोदितां गणपतिः सुण्डामृतं वर्षताद् नन्दीशः शुभवृष्टिमावितनुतां श्रीमान् गणाधीश्वरः वायुः सान्द्रसुखावः प्रवहतां देवाः समृद्धादयाः सम्पूर्तिदधतां सुखस्य नितरां विश्वेश्वरः प्रीयताम् श्रीविश्वेश्वरमन्दिरं प्रविलसेत् सम्पूर्णसिद्धं शुभं पुष्टं तुष्टसुखाकरं प्रभावतं सम्मोदमोदवहम् एतद्दर्शनकामना जगति सञ्जायेत सन्निन्दतः सर्वेषां भगवान् महेश्वर कृपापूर्णो निरीक्षेतनः।